सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उतामदत्तस्येषानः यदन्नेनादिरोहति एतावानस्य महिमा अथो ज्यायागिश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामदन्निवे त्रिपादोर्ध्वमुदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यद्गामत् साचनानशने अभि तस्मात् विराजजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत तस्मात् भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वत सन्तोषस्यासीराज्यम् ग्रीष्मयज्ञशरद्रविः सप्तास्यादन्वतिथयः त्रिसप्तसविधकृताः देवाय यज्ञन्धन्वानाः अबद्धन् पुरुषं वशन् तैयज्ञं परिषः प्रोक्षन्ने पुरुषादमग्रहः तेन देवापयसन्तः साध्यायशये तस्मात् यज्ञात् सर्वहुतः संवृतं वृषराज्यम् अशोकस्तागस्तग्रे वायुव्याने वारुण्यां काम्याश्रये तस्मात् यज्ञात् सर्वहुतः निजसामान्यज्ञे छन्दागुंसयज्ञे तस्मात् यजस्तस्मादजायत तस्मादश्वानजायन्त एके च भयागतः कामोहयज्ञे तस्मात् जाताजापयः यत्पुरुषं यतमः कथिता व्यकल्पयन् मुखज्ञमस्य गो बाहो कामोरोपादामुच्छेदे ब्राह्मणोऽस्य मुखमासीत् बाहुरादिन्यकृतः पूर्वोदरस्य यद्वैश्यः अद्धातुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत आध्यासेदन्तरिक्षम् शेषोद्यो समवर्तत अद्धां भूमिर्दिशश्रोत्रात् तथा लोकागं न कल्पयन् वेदाहमेतं पुरुषं महान्तम् नित्यमन्नन्दमसस्तु काले सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदति यदास्ते धाता पुरस्ताद्यमुदा दहार शक्रप्रविद्वान् प्रदिशश्चतस्रः तमेवं विद्वानमतैः भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् देहनागम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अध्रसम्भोगः पृथिवीरसाश्च विश्वकर्मणः समवर्धदाधि तस्य कृत्वा विदधद्रूपमेधे तत्पुरुषस्य विश्वपादानुमग्रे वेदाहमेदं पुरुषं महान्तम् नित्यपर्वन्तमसस्वरस्तात् तमेवं विद्वानमतयः भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे हन्तः अजायमानो बहुधा विजायते
यस्यैवं ब्राह्मणा विद्यात् तस्य देवाः संवसे प्रेष्ठते लक्ष्मी सपत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ जातम् इष्टं महिषान अमुं महिषान सर्वं महिषान ॐ शान्ति शान्ति शान्तिः एते वाद्यगुणा शोकसहिता कुर्वन्तु ते मङ्गलम्